गजेन्द्रमोक्षस्तोत्रम्। श्रीगजेन्द्र उवाच। ॐ नमो भगवते तस्मै यत एतच्चिदात्मकं पुरुषाय दिबीजाय परेशायाभिधीमहि। यस्मिन्निदं यतश्चेदं येनेदं या इदं स्वयं योऽस्मात् परस्माच्च परन्तं प्रपद्ये स्वयंभुवं। यः स्वात्मानीदं निजमाययार्पितं क्वचिद्विभातं क्वच तत्तिरोहितम् अविद्यदृक्साक्षुभयं तदीक्षते स आत्ममूलो भवतो मां परात्परः। कालेन पञ्चत्वमितेषु कृत्सत्सो लोकेषु पालेषु च सर्वहेतुषु तमस्तदासीद् गहनं गभीरं यस्तन्यपाले विराजिते विभुः। नायस्य देवा ऋषयः पदं विदो जन्तुः पुनः कोर्हति गन्तुमीरितं। यदा नटस्याकृतिभिर्विचेष्टतो दुरत्यानुक्रमणसमावतो दिद्भक्षो वो यस्य पदं सुमङ्गलं विमुक्तशङ्गामानयः सुसादनः। चरन्त्यलोकव्रतमदृणं वने भूतात्मभूताः सुहृदं न मे गतिः। न विद्यते यस्य च जन्म कर्म वा न नामरूपे गुणदोष एव वा तदापि लोकाप्ययसम्भवाय यः स्वामाययात्तान्यनुकालमुच्यते। तस्मै नमः परेशाय ब्रह्मणे अनन्तशक्तये अरूपायोरुरूपाय नमः आश्चर्यकर्मणे। नमः आत्मा प्रदीपाय साक्षिणे परमात्मने। नमो गिराविदूराय मनसश्चेतसामपि सत्त्वेन प्रतिलभ्याय नैष्कर्म्येण विपश्चिता। नमः कैवल्यनादाय निर्वाणसुखसम्पदे। नमः शान्ताय घोराय मूढाय गुणधर्मिणे निर्विशेषाय सौम्याय नमो ज्ञानगणाय च क्षेत्रज्ञाय नमस्तुभ्यं सर्वाध्यक्षाय साक्षिणे पुरुषायात्ममूलाय मूलप्रकृतये नमः। सर्वेन्द्रियगुणदृष्टे सर्वप्रत्ययहेतवे असाताच्छाय योक्ताय सदाभासाय ते नमः। नमो नमस्ते अखिलकारणाय निष्कारणाय अद्भुतकारणाय सर्वागमाम्नाय महार्णवाय नमोपवर्गाय परायणाय गुणारणिच्छिन्न चिदुष्मपाय ततोपविस्फूर्जित मानसाय नैष्कर्म्यभावेन विवर्जितागम स्वयं व्यप्रकाशाय नमस्करोमि। माद्भृक्प्रपन्नपशुपाशविमोचनाय मुक्ताय भूरि करुणाय नमो ललाय। स्वांसेन सर्वतनुबृस्मन्नपि प्रतीता प्रत्यग्भृते भगवते बृहते नमस्ते। आत्मात्मा जाप्तग्रहवित्तजनेषु शक्ते दुद्दृष्टापणाय गुणसङ्गविवर्जिताय मुक्तात्मभिः स्वहृदये परिभाविताय ज्ञानात्मने भगवते नम ईश्वराय। यं धर्मकामार्दनविमुक्तिकामा भजन्त इष्टां गतिमाप्नुवन्ति किं त्वा शिशोरात्स्यसि देहमव्ययं करोतु मे दप्रदयो विमोचनम्। एकान्तिनो यस्य न कञ्चनार्थं वाञ्छन्ति ये वै भगवत्प्रपन्नाः अत्यद्भुतं च तच्चरितं सुमङ्गलं गायन्त आनन्दसमुद्रमग्नाः तमक्षरं ब्रह्मपदं परेशामव्यक्त आध्यात्मिकयोगगम्यम् अतीन्द्रियं सूक्ष्ममिवातिदूरम् अनन्तमाद्यं परिपूर्णमीडे। यस्य ब्रह्मदयो देववेदा लोकाश्चराचराः नामरूपविभेदेन पल्व्याकलया कृताः। यदार्चिषोऽग्नेः सवित्सुदुर्गवस्तयोः निर्यान्ति संयान्त्य संकृत्य वोरुचः तदा यतोऽयं गुणसम्प्रवाहो बुद्धिर्मकानि शरीरवर्गाः सदैव देवासुरमर्त्यत्यं न श्रीणां षण्डो न पुमान् न जन्तुः। नायं गुणः कर्म न सन्न चापः निषेदशेषो जैतादशेषः जिजींषे नाहमिहामयाकी मन्तर्बहिश्चावृते
वयोन्या इच्छामि कालेन नायस्य विप्लवस्तस्यात्मलोकावरणस्य मोक्षं सोऽहं विश्वसृजं विश्वमनिश्वं विश्ववेदसं विश्वात्मानामजं ब्रह्म प्रणतोऽस्मि परं पदं योगरन्दितकर्माणो हृदि योगं विभाविते योगिनो यं प्रवश्यन्ति योगे संतं नतोऽस्म्यहं नमो नमस्तभ्यमसह्यवेगं शक्तित्रयावं द्विगुणायां प्रपन्नपालाय दुरन्तशक्ते करेन्द्रियाणामनव्यवर्तन्ते नायं वेद स्वमात्मानाय व्यक्त्यां हन्दिया हतं तं दुरत्यया माहात्म्यं भगवतं मतोऽस्म्यहम्। ॐ नमो भगवते वासुदेवाय। यदक्षरं पदभ्रष्टं मात्राहीनं तु यद्भवेत् तत्सर्वं क्षम्यतां देवा नारायण नमोऽस्तु ते। हरिः ओं तत्सत्।